पातांजल योगसूत्र पाठः प्रथमो अध्यायः समाधिपादः। अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानं वृत्तिसारूप्यम् इतरत्र वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः प्रमाणविपर्यविकल्पनिद्रास्मृतयः प्रत्यक्षानुमानागमाः प्रमाणानि विपर्यो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम् शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः अभावप्रत्यालम्बनावृत्तिनिद्रा अनुभूतविषया सम्प्रमोषः स्मृतिः अभ्यासवैराग्याभ्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्य सत्कारासेवितो दृढभूमिः दृष्टानुश्रविकविषयवितृष्णस्य वशीकारसंज्ञा वैराग्यं तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम् वितर्कविचारानन्दस्मितानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभ्यासपूर्वः संस्कारशेषो वन्यः भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धावीरस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानामासन्नः मृदुमध्याधिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद् वा क्लेशकर्मविपाकाशैरप्रामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञत्वबीजं स पूर्वेषामपि गुरुः कालेन अनवच्छेदात् तस्य वाचकः प्रणवः तज्जपः तदर्थभावनं ततः प्रत्यक्चेतनाधिगमो अप्यन्तरायाभावाश्च व्याधिसत्यान् संशय प्रमादालस्य अविरति भ्रान्तिदर्शना अलब्धभूमिकत्व अनवस्थित्वानि चित्तविक्षेपास्ते अन्तरायाः दुःखदौर्मनस्याङ्गमेजयत्व श्वासप्रश्वासाविक्षेपसहभुवः तत्प्रतिषेधार्थम् एकतत्त्वाभ्यासः मैत्रीकरुणामुदितोपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनं प्रच्छर्दन् विधारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरुत्पन्ना मनसा स्थितिनिबन्धनी विशोका वा ज्योतिष्मती वीतरागविषयं वा चित्तं स्वप्ननिद्राज्ञानालम्बनं वा यथा अभिमतध्यानाद् वा परमाणु परममहत्त्वानन्तोऽस्य वशीकारः परमाणु परममहत्त्वान्तोऽस्य वशीकारः क्षीणवृत्तेरभिजातस्यैव मणेर्गृहीतृग्रहणग्राहेषु ततस्तज्जनतासमापत्तिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का समापत्तिः स्मृतिपरिशुद्धौ स्वरूपशून्यमेव अर्थमात्रनिर्भासा निर्वितर्का एतैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्व
च लिङ्गपर्यवसानं ता एव सबीजः समाधिः निर्विचारवैसाराद्ये अध्यात्मप्रसादः ऋतंभरा तत्र प्रज्ञा श्रुतनुमानप्राज्याभ्याम् अन्यविषया विशेषार्थत्वात् तच्च संस्कारो अन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधान् निर्वीजः समाधिः इति प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। साधनपादः। तपः स्वाध्यायीश्वरप्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मिता रागद्वेषाविनिवेशाः पञ्चक्लेशाः अविद्याक्षेत्रम् उतरेषां प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्याशुचि दुःखानात्मसु नित्यशुचि सुखात्मख्यातिरविद्या दृग्दर्शनशक्तयोरेकात्मते अवस्मिता सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तथा रूढो विन्वेषः ते प्रतिप्रसव हेयाः सूक्ष्माः ध्यानहेयास्तद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जात्यायुर्भोगाः ते आह्लादपरितापफलाः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कारदुःखैर्गुणवृत्तिविरोधाश्च दुःखमेव सर्वं विवेकिनः हेयं दुःखम् अनागतम् दृष्टदृश्यो संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं भूतेन्द्रियात्मकं भोगापवर्गार्थं दृश्यम् विशेषविशेषलिङ्गमात्रालिङ्गानि गुणपर्वाणि द्रष्टादृश्यमात्रः शुद्धोऽपि प्रत्ययानुपस्यः तदर्थ एव दृश्यस्यात्मा कृतार्थं प्रति नष्टमप्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्तयो स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तद्भावात् संयोगभावो हानं तदृशेः कैवल्यम् विवेकख्यातिर्विपल्लवाहानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योगाङ्गनुष्ठानाद् अशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातेः यं नियमासन् प्राणायाम प्रत्याहार धारणा ध्यान समाधयो अष्टमङ्गानि अहिंसा सत्यस्तेय ब्रह्मचर्य परिग्रहायमाः एते जातिदेशकाल समयाननविच्छिन्नाः सार्वभौमा महाव्रतम् शौच संतोष तप स्वाध्याय ईश्वर प्रणिधानानि नियमाः वितर्कबाधने प्रतिपक्ष भावनम् वितर्काहिंसादयः कृतकारितानुमोदिता लोभक्रोधमोहपूर्वका मृदुमध्यधिमात्रा दुःखज्ञानानन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरित्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः
अपरिग्रहस्थैर्ये जन्मकथान्तासम्बोधः शौचात् स्वाङ्जुगुप्सा परैर्संसर्गः सत्त्वशुद्धिः सौम्यनस्य एकाग्रेन्द्रिय जयात्मदर्शनयोगत्वानि च सन्तोषादनुत्तमः सुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयात्तपसः स्वाध्यायातिष्ठिदेवतासंप्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखमासनं प्रयत्नशैथिल्यानानन्तसम्मापतिभ्यां ततो द्वन्द्वानभिघातः तस्मिन् सति श्वासप्रश्वासयोर्गतिर्विच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भवृत्तिः देशकालसङ्ख्याभिः परिदृष्टो दीर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः ततः क्षीयते प्रकाशावरणं धारणासु च योग्यता मनसः स्वविषयासंप्रयोगे चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः ततः परमावस्थेन्द्रियाणाम् इति द्वितीयोपादः अध्यायः साधनपादः। अथ तृतीयोऽध्यायः विभूतिपादः। देशबन्धचित्तस्य धारणा तत्र प्रत्येकतानताध्यानं तदेवार्थमात्रनिर्भासं स्वरूपशून्यमिव समाधिः त्रयमेकत्र संयमः तज्जयात् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गं पूर्वेभ्यः तदपि बहिरङ्गं निर्बीजस्य वियुत्थान निरोध संस्कारयोरभिभव प्रादुर्भावो निरोध क्षणचित्तान्वयो निरोध परिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थैकाग्रतयोः क्षयोदयो चित्तस्य समाधिपरिणामः शान्तोदितौ तुल्यप्रत्ययौ चित्तस्यैकाग्रता परिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणा अवस्था परिणामा व्याख्यातः शान्तोदिता व्यपदेश्य धर्मानुपाती धर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रय संयमादतीतनागतज्ञानं शब्दार्थप्रत्ययान्नमितरे तराध्यासात् संसरत्तप्रविभागसंयमात् सर्वभूतऋतज्ञानम् शब्दार्थप्रत्ययानाम् इतरेतराध्यासात् संस्करस्तत्प्रविभागसंयमात् सर्वभूतऋतज्ञानं संस्कारसाक्षात् करणात् पूर्वज्ञातिज्ञानं प्रत्ययस्य परचित्तज्ञानं न च तत्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तद्ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशसंयोगे अन्तर्ध्यानम् एतेन शब्दान्तर्ध्यानमुक्तं सोपक्रमं निरुपक्रमं च कर्म तत्संयमादपरान्तज्ञानमरिष्टेभ्यो वा मैत्र्यादिषु बलानि बलेषु हस्तिबलादीनि प्रवृत्त्यालोकन्यासात् सूक्ष्मव्यवहित विप्रप्रकृष्टज्ञानं भुवनज्ञानं सूर्ये संयमात्
चन्द्रे ताराव्यूः ज्ञानं ध्रुवे तद्गतिं ज्ञानं ध्रुवे तद्गतिज्ञानं नाभिचक्रे कायव्यूः ज्ञानं कण्ठकूपे च्युतिपिपासा निवृत्तिः कूर्मनाड्याम् स्थैर्यं मूर्धज्योतिषि सिद्धदर्शनं प्रातिभादवा सर्वं हृदये चित्तसंविति सत्यपुरुषयोरत्यन्तसंकीर्णयो प्रत्यया विशेषाद्भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानं ततः प्रातिभिश्रावणवेदनादर्शास्वादवार्ता जायन्ते ते समाधा उपसर्गा व्युत्थाने सिद्धयः बन्धकारणशैथिल्यात् प्रचारसंवेदनाश्च चित्तस्य परशरीरावेशः उदानचयाज्जलपङ्ककण्टकदिस्वङ्गः उत क्रान्तिश्च समानचयात् प्रज्वलनं श्रोत्राकाशयोः सम्बन्धसंयमाद्दिव्यं श्रोत्रं कायकाशयोः सम्बन्धसंयमात् लघुतूलसमापत्तिश्चाकाशगमनं बहिर्कल्पिता वृत्तिर्महाविदेहा ततः प्रकाशावरणक्षयः स्थूलस्वरूप सूक्ष्मानि अवयर्थात्तत्त्वसंयमाद्भूतजयः स्थूलस्वरूप सूक्ष्मान्नवयर्थत्वात् संयमात् भूतजयः स्थूलस्वरूप सूक्ष्मानि अवयो अर्थवत् संयमात् भूतजयः स्थूलस्वरूप सूक्ष्मान्वय अर्थत्वत् संयमात् भूतजयः स्थूलस्वरूप सूक्ष्मन्वय अर्थवत् संयमात् भूतजयः ततो अणिमादिप्रादुर्भावः कायसम्पद्धर्मानभिघातश्च रूपलावण्यबलवज्रः संहननत्वानि कायसम्पत् ग्रहणस्वरूपास्मितान् अवयवर्थवत् संयमादिन्द्रियजयः ततो मनोजवित्वं विकरणभावः प्रधानजयश्च सत्त्वपुरुषान्यताख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यं स्थानूपनिमन्त्रणे संघस्य मया करणं पुनरनिष्टप्रसङ्गात् क्षणतत्क्रमयोः संयमाद्विवेकजं ज्ञानं जातिलक्षणदेशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिपत्तिः तारकं सर्वविषयं सर्वथा विषयक्रमञ्चेति विवेकजं ज्ञानं सत्त्वपुरुषयोः शुद्धिसाम्ये कैवल्यमिति इति तृतीयोऽध्यायः। अथ चतुर्थोऽध्यायः कैवल्यपादः। जन्मौषधिमन्त्रतपः समाधिजाः सिद्धयः जात्यान्तरपरिणामः प्रकृत्या पुरात् निमित्तं प्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तानि अस्मिता मात्रात्
प्रवृत्तभेदे प्रयोजकं चित्तमेकम् अनेकेषां तत्र ध्यानजं मनाशयम् कर्म शुक्लकृष्णं योगिनस्त्रिविधम् इतरेषां ततस्तद्विपाकानुगुणानामेव अभिव्यक्तिर्वासनानां व्यवहितानामप्यानन्तर्यं स्मृतिसंस्कारयोरेकरूपत्वात् तासां मनादित्वं चाशिषो नित्यत्वात् हेतुफलाश्रय अलम्बनै सङ्गृहीतत्वादेशे येषां भावे तदभावः हेतुफलाश्रयालम्बनैः सङ्गृहीत्वाद् येषाम् अभावे तदभावः अतीतनागतं स्वरूपतो अस्ति अध्वभेदाद्धर्माणाम् ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वात् वस्तुतत्त्वं वस्तुसाम्ये चित्तभेदात्योर्विभक्तः पन्थाः तदुपरागापेक्षित्वात् चित्तस्य वस्तु ज्ञाताज्ञातं सदा ज्ञातश्चित्तवृत्तयस्तत्प्रभोः पुरुषस्यापरिणामित्वात् न चैकचित्ततन्त्रं वस्तु तत्प्रमाणकं तदा किं स्यात् न तत्स्वभासं दृश्यत्वात् एकसमये चोभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेरतिप्रसङ्गः स्मृतिसङ्करश्च चित्तेरप्रतिसङ्क्रामयास्तदाकारापत्तौ स्वबुद्धिसंवेदनं दृष्टदृश्ययोरपरक्तं चित्तं सर्वार्थं तदसंख्ये वासनाभिश्चत्रमपि परार्थं संहत्यकारित्वात् तदसंख्ये वासनाभिश्चित्रमपि परार्थं संहत्यकारित्वात् विशेषदर्शिन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्रागभारं चित्तं तच्छिद्रेषु प्रत्यान्तराणि संस्कारेभ्यः हानमेषां क्लेशवदुक्तम् प्रसङ्ख्याने अकुसीदस्य सर्वथा विवेख्यातेर्धर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्यानन्त्यात् ज्ञेयम् अल्पम् ततः कृतार्थानां परिणामक्रमसमाप्तिर्गुणानां क्षणप्रतियोगी परिणामपरान्तर्निग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरेति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरिति इति चतुर्थोऽध्यायः कैवल्यपादः। ॐ भगवान् पतञ्जलि स्तुतिः। ॐ योगेन चित्तस्य पदेन वाचां मलं
शरीरस्य तु वैद्यकेन यो अपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि पतञ्जलिं प्राञ्जलिरानतोऽस्मि। ॐ शान्ति शान्ति शान्तिः।